सारशिकातिथीव्रम् सुदर्शनम् भास्करकोटितुल्यम् सुरद्विषाम् प्राणविनाशिविष्णोः चक्रम् सदाहम् शरणम् प्रपद्ये विष्णोर्मुखोत्थानिरपूरितस्य यस्य ध्वनिर्धानवदर्पहन्ता तम् पाञ्चजन्यम् शशिकोटिशुभ्रम् शङ्कम् सदाहम् शरणम् प्रपद्ये हिरण्मयीम् मेरुसमानसारायिकहन्त्रीम् वैकुण्ठवामाग्रकराभिमृष्टाम् गदाम् सदाहम् शरणम् प्रपद्ये रक्षोऽसुराणाम् कठिनोग्रकण्ठच्छेदक्षरक्षोनितदिग्धधारम् तम् नन्दकम् नाम हरेः प्रदीप्तम् खड्गम् सदाहम् शरणम् प्रपद्ये यज्ञादिनादश्रवणात् सुराणाम् चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्या शनिपानवशिः शार्कम् सदाहम् शरणम् प्रपद्ये इमम् हरेः पञ्चमहायुधानाम् स्तवम् पठेद्योऽनुदिनम् प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति महापद्मसद्मे महादेवि पद्मे महापद्मगात्रे महापद्मनेत्रे महामातृतत्त्वप्रपूर्णान्तरङ्गे महाभक्तवन्दे महासत्यसन्दे महामन्त्रमान्ये महाश्रीपदान्ये महाविश्वमाङ्गल्यभाग्यप्रपूर्णे महालक्ष्मि माम् पाहि अलमेर्मङ्गे गोविन्द गोविन्द।